नमो नमः। अधुना श्रीमद्भगवद्गीतायाः षोडशोऽध्यायस्य अष्टमश्लोकः व्याख्यायते। असत्यम् अप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कमहेतुकम्। असत्यम् अप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहेतुकम्। असत्यम् अप्रतिष्ठम्, अनेके आसुरीस्वभावस्य जनाः कथयन्ति यत् इदं जगत् मिथ्या अस्ति। अस्य कोऽपि आधारः नास्ति। अप्रतिष्ठम्, अस्य जगतः कोऽपि आधारः नास्ति। जगत् आहुः अनीश्वरम्, इदं जगत् अनीश्वरम् अस्ति। ईश्वरः नाम्ना केनचित् इदं जगत् न सृष्टम्, ईश्वरसृष्टम् इदं जगत् नास्ति इति आसुरिकाः चिन्तयन्ति। अपरस्परसम्भूतम्, अपरस्पर कारणं विना सम्भूतम् उत्पन्नम्, अर्थात् विना कारणम् एव सृष्टेः रचना अभूत्, सृष्टेः संरचना निर्माणं कारणं विना एव अभवत्। किं कारणं विना कार्यं भवति? कदापि न। परन्तु एते आसुरिकाः चिन्तयन्ति यत् विना कारणं सृष्टिः अभवत्, आक्सिडेण्टल् एवम् अभवत्। किमन्यत् कामहेतुकम्, कामहेतुकम्, काम एव कारणम् अस्ति। कामस्य कारणात् एव सृष्टिः, अन्यत् किमपि कारणं नास्ति। अपरस्परसम्भूतं किम्? अन्यत् कामहेतुकं, कामः एव हेतुः वर्तते। अस्य विशेषस्य हेतोः कारणात् एव सृष्टेः सृष्टिः इति आसुरस्वभावस्य जनाः कथयन्ति। असत्यम् अप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहेतुकम्। असत्यम् अप्रतिष्ठं, जगत् मिथ्या एव अस्ति, निराधारः एव अस्ति, अस्य कोऽपि आधारः नास्ति। ईश्वरः नास्य षष्ठा, सृष्टिः एव कारणं विना अभवत्। कामः एव एककारणं, यस्मात् कारणात् इयं सृष्टिः। एवम् आसुरिकस्वभावस्य स्वभावानां जनानाम् एव विचारः अस्ति। नमो नमः।